श्रीमङ्गलचण्डिकास्तोत्रम्। देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वाग्निशुद्धां शुकाधानं रत्नभूषणभूषितां बिभ्रतीं कबरीभारां मल्लिकामाल्यभूषितां बिम्बौष्णीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्दास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पोतरूपां वरां भजे। देव्यास्य ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः। शङ्कर उवाच रक्ष रक्ष जगन्मातर्देवी मङ्गलचण्डिके संहर्ति विपदां राशेर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलेर्हर्ष सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततम् मंगाधिष्ठातृदेवी मंगलानां च मंगले संसारमंगलाधारे मोक्षमंगलदायिनी सारे च मंगलाधारे पारे त्वं सर्वकर्मणां प्रतिमंगलवारे च पूज्ये त्वं मंगलप्रदे स्तोत्रेणानेन शम्भुश्च श्रुत्वा मंगलचण्डिकां प्रतिमंगलवारे च पूजां कृत्वा गतशिवा। देव्यास्य मंगलस्तोत्रं यः शृणोति समाहिता तन्मङ्गलं भवेच्च श्वन्न भवेत् तदमङ्गलम्। प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन गृहाण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरेभिश्च पूजिता। पञ्चमे मङ्गला काङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरा। देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्यास्य मङ्गलस्तोत्रं यः शृणोति समाहिता तन्मङ्गलं भवेच्च श्वन्न भवेत् तदमङ्गलम्। वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायणसंवादे चतुश्चत्वारिंशोऽध्याये मङ्गलचण्डिकास्तोत्रं सम्पूर्णम्।